सति आचार्यस्य गमने कदाचिन् मुक्तिदायकं काशी क्षेत्रं प्रति सह गौर्या मार्गेषु शंकरं अन्त्यवेशधरं दृष्ट्वा गच्च गच्च इति अब्रवीत्। शंकरः सोपि चांडालः तं पुनः प्राह शंकरं अन्नमयात् अन्नमयं अथवा चैतन्यमेव चैतन्यात्। हे द्विजवर दूरी कर्तुं वांछसि किं ब्रूहि गच्च गच्छेति। किं गंगाम्बुनिबिम्बितेम्बरमणौ चण्डालवाटीपयः पूरे चान्तरमस्तिकाञ्चनघटी मृत्कुम्भयोर्माम्बरे प्रत्यग्वस्तुनि निस्तरङ्गसहजान् आनन्दावबोधाम्बुदौ विप्रोयं श्वपचोयमित्यपि महान् कोऽयं विभेद भ्रमः। जाग्रत्स्वप्नसुषुप्तिषु स्फुटतराया संविदुज्जृम्भते या ब्रह्मादिपिपीलिकान्ततनुषु प्रोता जगत्साक्षिणी। सैवाहं न च दृश्यवस्त्विति दृढप्रज्ञापि यस्यास्ति चेत् चाण्डालोऽस्तु स तु द्विजोऽस्तु गुरुरित्येषा मनीषा मम। ब्रह्मैवाहमिदं यदच्च सकलं चिन्मात्र विस्तारितं सर्वं चैतद विद्यया त्रिगुणया अशेषं मया कल्पितम्। इत्थं यस्य दृढामति सुखतरे नित्ये परे निर्मले चाण्डालोऽस्तु स तु द्विजोऽस्तु गुरुरित्येषा मनीषा मम। शश्वन्नश्वरमेव विश्वमखिलं निश्चित्य वाचा गुरो नित्यं ब्रह्म निरन्तरं विमृशता निर्व्याज शान्तात्मना। भूतं भावि च दुष्कृतं प्रदहता संविन्मये पावके प्रारब्धाय समर्पितं स्ववपुः इत्येषा मनीषा मम। या तिर्यङ्नरदेवतादिभिः अहमित्यन्तः स्फुटा गृह्यते यद्भासा हृदयाक्षदेहविषया भान्ति स्वतो चेतना तां भास्यैः पिहितार्कमण्डलनिभां स्फूर्तिं सदा भावयन् योगी निवृतमानसो हि गुरुः इत्येषा मनीषा मम। यत्सौख्याम्भुदिलेशलेशत इमे शक्रादयो निवृता यच्चित्ते नितरां प्रशान्तकलने लब्ध्वा मुनिर्निवृतः। यस्मिन् नित्यसुखाम्भुदौ घलितधीः ब्रह्मैव न
ब्रह्मविद् यः कश्चित् स सुरेन्द्र वन्दितपदो नूनं मनीषा मम मौन व्याख्या प्रकटित पर ब्रह्मतत्त्वं युवानं वर्षिष्ठान्थे वसदृशिगणैः आवृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रम् आनन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीढे वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमाराधि त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानम् शिष्यास्तु चिन्न संशयाः निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः छिद्गनाय महेशाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः विश्वं दर्पणदृश्यमाणनगरी तुल्यं निजान्तार्गतम् पश्यन्नात्मनि मायया बहिरिवो भूतं यदा निद्रया यत्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलन वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महा योगेव स्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणां सदात्मकम् असत्कल्पार्थकं वासते साक्षातत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत्साक्षात्करणाद्भवे
न पुनरावृत्तिर्भवाम्बोनिदौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। नानाछिद्रघटोदरस्थितमः दीपप्रभास्वरम् ज्ञानं यस्य तु चक्षुराधिकरणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात् एतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। देहं प्राणमपि इन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमास्त्वहमिति भ्रान्ता भृशं वादिनः। मायाशक्तिविलासकल्पितमघ व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्दुसदृशः मायासमाच्छादनात् सन्मात्रकरणोपसंहरणतः यो भूसुषुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्तास्वपि व्यावृत्तास्वनुवर्तमानममित्यन्तस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामिसम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रति वाय एष पुरुषः मायापरिभ्रामितः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। भूरं भांस्यनलो निलोम्बरमहत् नातो हिमांशु पुमान् इत्याह भाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकं नान्यत् किञ्चन विद्यते विमृषदां यस्मात् परस्माद् विभो तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे
तेनास्य श्रवणात् तदर्थमननात् ध्यानाच्च संकीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यात् ईश्वरत्वं स्वतः सिद्ध्येतत् पुनरष्टदा परिणतं च ऐश्वर्यमव्याहतम्। भज गोविंदम् भज गोविंदम् गोविंदम् भज मूढमते संप्राप्ते सन् निहिते काले नहि नहि रक्षति दु कृंकरने मूढजहि धनागमतृष्णां कुरु सद्बुद्धि मनसि वितृष्णां यल्लभसे निज कर्मोपात्तं वित्तं तेन विनोदय चित्तम् सत्संगत्वे निसंगत्वं निसंगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्तिः। भज गोविंदम् भज गोविंदम् गोविंदम् भज मूढमते संप्राप्ते सन् निहिते काले नहि नहि रक्षति दु कृंकरने। हरि ओम श्री गुरुभ्यो नमः।